वैष्णवाय नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः श्रीवेदाय नमः पद्मनाभाय नमः दामोदराय नमः संकृष्णाय नमः वासुदेवाय नमः वृद्धन्नाय नमः वृद्धाय नमः प्रजाक्तमाय नमः लक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः तिष्ठन्तपर्वजातः एते बालकाः एतेषामविरोधेनां ब्रह्मकर्मसमारभे एतं भोगं ओम स्वाहा ओम महामुञ्जनः ओम तपः ओम सत्यं ओम तत्सवितुर्वरेण्यं इंजन मृगोदरस्त्रीमः ध्येयनः प्रचोदय आगमापोज्यतिरसंतं ब्रह्म भूर्भुवस्वरं श्री भगवदाग्नेय भगवद्गीतासाधनं द्वितीयमुहूर्ते श्री महाविष्णुराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः विद्यावराध्ये श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमभागे जम्बूद्वीपे भद्रवशे वदगण्डे मेरुशिक्षणविभागे श्रीशैलस्य वायुविभागे महानद्यवे मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चन्द्रमायणाश्री नवनामसंवत्सरे शुभपक्षे सुपतितो शुभवासे शुभनक्षत्रे शुभयोगकरण एवं विशेषणविशिष्टायाम् अस्यां शुभजितो अस्य जमानस्य गोत्रस्नास्य गौतमस्य गोपालाचार्यं सत्यवतीनाम्यस्य यामिनीनन्दस्य दामिनीनं जयकुटुम्बानां गौतमस्य मणिरामाचार्यं च लक्ष्मीसमानं जयकुटुम्बानां गौतमस्य कृष्णमाचार्यं सूर्यमण्डलं ऐश्वर्यनं च हेमन्तस्य जयकुटुम्बानां ब्रह्मऋषिपत्रस्य अमरदीपनाम्यस्य कल्याणनाम्यस्य अक्षितलक्ष्मीनाम्यस्य ऋतिकानं जयकुटुम्बानां सनातनपत्रस्य अशोकचार्यनाम्यस्य लक्ष्मीनाम्यस्य संतोषकुमारनाम्यस्य रमज्योतिनाम्यस्य कार्तिकेयनाम्यस्य भानुप्रियानाम्यस्य स्वातिनां जयकुटुम्बानां अक्षितपत्रस्य अशोकनाम्यस्य रूपाणीनाम्यस्य कौशिकनाम्यस्य सूरण्यनां जयकुटुम्बानां सुवर्णपत्रस्य लिङ्गमूर्तिनाम्यस्य वैशल्यं जयकुटुम्बानां पालकुलपत्रस्य वेङ्कटरमणस्य श्रीजनं साईमानसनं साईमानसनं जयकुटुम्बानां शिरसारपत्रस्य नारायणनाम्यस्य नमोदस्य कृष्णसेनं जयकुटुम्बानां पालकुलपत्रस्य कृष्णारेड्नाम्यस्य उमानाम्यस्य साईप्रसन्नं जयकुटुम्बानां कृष्णपत्रस्य शरच्चन्द्रारेड्नं सुज्ञानं भगवान् विवेकानन्दं जयकुटुम्बानां कृष्णपत्रस्य हर्षवर्धन रेड्डिनाम्यस्य मनीषानाम्यस्य नरसिंहनाम्यस्य इंदुमतीनं जयकुटुम्बानां राङ्केयन्सुभद्रस्य श्रीशैलनाम्यस्य विजयलक्ष्मणं श्रीकान्तनाम्यस्य अनुषानाम्यस्य वन्दिकानं श्रीनाथं श्रवणतिनं सहस्रं जयकुटुम्बानां कश्यपपत्रस्य मुखे शेषिनं सोनिनाम्यस्य विकासं सविशेखं जयकुटुम्बानां चरुक्नलभद्रस्य महिवालिनं मन्दिरं विष्णुदिनं कवितनं जयकुटुम्बानां सौरसेनभद्रस्य मनोचरणं सुजातनं मनोचरणामदेशस्य सुजातानाम्यस्य सहस्रं सुजातानाम्यस्य कृष्णानाम्यस्य बालाजी वेङ्कटनं जयकुटुम्बानां दामोदरस्य वेङ्कटरमणानाम्यस्य लक्ष्मणं जयकुटुम्बानां भगवान् शिवस्य वंशीकृष्णांचा हेमदानं जयकुटुम्बानां वैद्युतमहाशेखरस्य विजयकुमारांस्य कल्याणांस्य विष्णुवादिकांस्य युवांशुर्यनं जयकुटुम्बानां वृषक्लपत्रस्य विकासांस्य पावनांस्य लक्ष्मीश्वरांस्य वैभवानं जयकुटुम्बानां अक्षतलपत्रस्य वामशङ्करनारायणस्य अनितानायनं कवियानायनं शनिशनायनं जयकुटुम्बानां अनेशानायडुनाम्यस्य सहकुटुम्बानां मिगुलुपार्वतस्य मल्लेशनाम्यस्य नागमण्डलस्य परमेश्वरं साहित्यानंद माधवनं जयकुटुम्बानां श्रीपल्लवत्रस्य नागवेङ्कटसन्दीपनाम्यस्य मौलिकानाम्यस्य ज्ञानविकेन्द्रानाम्यस्य वेङ्कटरामस्य श्यामनानं जयकुटुम्बानां कृष्णपत्रस्य हरेष्टान्यस्य नागरायणस्य मनीश्वरं सात्विकान्यस्य मन्वेकान्यस्य मनम्मानं जयकुटुम्बानां बैलिबलभद्रस्य बाबुराणंस्य शिवकुमारानंस्य कृष्णहिरण्यस्य विनय गाडीनंस्य दीप्तिमानंस्य ज्ञानंस्य वैद्यनं जयकुटुम्बानां पशुपनैलगोत्रस्य सत्यनारायणस्य चन्द्रकरणस्य
नवीन कुमारं सुनीतानं सहस्रं लक्ष्मीनं जयकुलमानं व्यालकुलवत्रस्य मोहनरेड्डिनस्य वाणिनन्दस्य ऋषिकेशनं जयकुलमानं चरुकुलवत्रस्य वेणुगोपालरेड्डिनस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डिनस्य हरिवर्धनरेड्डिनस्य जयकुलमानं पशुपुनीलवत्रस्य शिवप्रसादानस्य स्वाधीनस्य सौरदेदान सुब्बारावस्य वेंकटरमणानं जयकुलमानं भारतवर्षस्य श्रीकांत जयकुलमानं गौरवस्य नरेंद्रगौणानस्य अनिलवंश सुचरितानस्य अजेशं सुचरितानं सतीशगौणानस्य सुचरितानं साहित्यगौणानस्य कृतिकानस्य वेणुकुमारगौणानस्य अवंतिकानं जयकुलमानं कौंडिन्यवत्रस्य श्रीधरगौणानस्य रतिकानस्य सैन्यानस्य एषैगौणानस्य सागेनस्य सहकुलमानं कौंडिन्यवत्रस्य नागभूषणगौणानस्य सौरभ्यनानस्य साहित्यदेवं संगीतं सहकुलमानं गिरिकावरणवत्रस्य वेंकटरमणमूर्तिनानस्य शरणनानस्य फल्गुनानं सहकुलमानं रामादेवत्रस्य संदीपनानस्य श्रावणश्रेयन्दनं सहकुलमानं भाषणवत्रस्य नागराजनानस्य श्रीलतानस्य शिवकुमारनानस्य आकांक्षानस्य सहकुलमानं रविकुलवत्रस्य चन्द्रवर्णनं मृदुनं अकुलजनं मृदुनशिष्णं निर्विनं सहकुलमानं नागसेवत्रस्य शान्तिस्वरूपपात्राणान्यस्य प्रवालिनान्यस्य यानं सहकुलमानं मिथुनवत्रस्य ईश्वरानस्य देशिकुमारस्य ईश्वरसत्यवचनान्यस्य लोकेशनानस्य पुरशरणानस्य मिहिरानस्य किशोरानस्य कीर्तनानस्य निखिलानस्य निकितानस्य गाण्डवेनानस्य नीतनजिष्णं सहकुलमानं आर्तवेदवत्रस्य सूर्यनारायणमूर्तिनामस्य अरुणाश्रमं सहकुलमानं कौंडिन्यवत्रस्य कनकराजनं सीतानां युक्तिकान्तं सहकुलमानं मुक्तिनेरवत्रस्य शिवशङ्कररेड्डिनां दोषानं अयिष्टानां सर्वानां सहकुलमानं दिलाकरवत्रस्य वनकुमारनामस्य पद्मावती गणमनं धन्यनं सहकुलमानं वसिष्ठमहर्षिवत्रस्य किरणकुमारनामस्य प्रियाङ्कानामस्य इक्षितानामस्य जयरामनं सहकुलमानं दक्षिणमहामूलवत्रस्य शंकरनामस्य लक्ष्मीदेवीनामस्य मनोहरनामस्य भानुतेजानामस्य मिहिरानामस्य गौतमनामस्य सहकुलमानं मार्कण्डेयवत्रस्य अच्युतरावणामस्य सुवर्णं संहितानं चरितानं सहकुलमानं भारतीयसुपुत्रस्य सांबशिवपाटनामस्य शरदानामस्य श्राव्यानामस्य श्रुतिनामस्य प्रभादेवीनां सहकुलमानं वसिष्ठमहर्षिवत्रस्य साहित्यनामस्य श्रवणश्रीहानं सहकुलमानं मार्कण्डेयवत्रस्य राममोहन रावणामस्य रेणुकानामस्य साहिप्रेक्षानामस्य शोभानं सहकुलमानं मार्कण्डेयवत्रस्य राममोहन रावणामस्य रेणुकानामस्य साहिप्रेक्षानामस्य प्रीतीनां सहकुलमानं छन्दकुलवत्रस्य सन्तोषकुमारनामस्य रजितानामस्य वेङ्कटरमणानं सहकुलमानं गौरवसुत्रस्य पट्टाभिरामाचलनामस्य माधवेन सहकुलमानं भार्गवसुत्रस्य रविचन्द्रनामस्य रामानन्दनं सहकुलमानं आत्रेयवत्रस्य एवमन्दिरं लक्ष्मीप्रियं लक्ष्मीवृक्षं सहकुलमानं देवरोलवत्रस्य रवीन्द्रनाथकं सुवर्णहरिवृक्षं कार्तिकेयस्य रामसुब्बाणि नागेश्वरं सहकुलमानं कश्यपरिषदस्य अनुदानस्य अभिषेकं सहकुलमानं कश्यपरिषदस्य अष्टपरिषदस्य वेणुकुमारनामस्य अमानामस्य रक्तनामस्य मानसेन सहकुलमानं मुत्यं पेडपत्रस्य सरोजिनीबाईनामस्य आध्यानामस्य श्रीनिवासन कवितां सिद्धार्थानं सहस्रानं सहकुलमानं मुत्यं पेडपत्रस्य सोमराजवत्रस्य इंदिराबाईनामस्य मोहनजोगमत श्रुतिनां दक्षिणं सहकुलमानं बलिवत्रस्य
राजेन्द्रकांच निर्माण निर्दिशं धनिशं धर्ममानं निर्मलानंद निर्दिशं धनिशं धर्ममानं प्रसारवर्ग सबशीवन देवगणस्य अक्षेत्रनं देवगण धर्ममानं भारतवर्गस्य दत्तशं निर्माणं नेमं धर्ममानं मार्कंडेयवर्गस्य श्रीकान्तस्य महेश्वरनस्य अक्षेत्रनस्य अरुषं धर्ममानं सुरवर्गस्य विश्वनाथ प्रतापयदनं सुदनं श्रेयांचदं निधीशयदनं धर्ममानं पशुनिवर्गस्य अशोकमातांस्य चारगणस्य हरेशनस्य विक्टोरियन विद्यान सुन्दरं धर्ममानं पाण्डववर्गस्य बालकृष्णनस्य मण्डलं प्रधान देशनं महेश्वर देवानंद धर्ममानं बडवर्षस्य सत्यपतिदेव्यां शिवकुमारस्य श्रीगौरीनस्य निष्कानस्य अर्जुनस्य पादसारनमस्वतं श्रीराम धर्ममानं योगर्लवतस्य दयानन्दस्य वरदक्षिणस्य वाणसंगमस्य नागराजयदं धर्मकुटुम्बानां कुलमावतस्य रचनस्य जीवनस्य अक्षतांश निश्चनं धर्मकुटुम्बानां अनुकूलवर्गस्य साहिरणस्य प्रतिपान सैनिकानन्दं धर्मकुटुम्बानां गोचरवतस्य अरसमहानस्य लक्ष्मणस्य चन्द्रशेखरस्य लतानस्य धर्मकुटुम्बानां कुशलपदस्य गीतश्रीनस्य राजनस्य इन्द्रहासनस्य रामायणस्य धर्मकुटुम्बानां भारतदूतस्य प्रसन्नबालनस्य अञ्जारानस्य ईश्वरनस्य रक्षितानस्य कार्तिकेयनस्य धर्मकुटुम्बानां जमदग्निवर्गस्य शंकरानन्दस्य शोभारानन्दस्य शिवकुमारनन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशनन्दस्य श्रीयानंद धर्मकुटुम्बानां गौण्यवर्गस्य गौण्यवर्गस्य जयराम गौडनन्दस्य रानीनन्दस्य अरुणकुमारनन्दस्य निकितानन्दस्य हर्षवर्धनन्दस्य हर्षवर्धनन्दस्य धर्मकुटुम्बानां चंद्रपालवर्गस्य हरिप्रसादरेड्डं ज्योतिर्नृत्येन्द्र प्रसादरेड्डं विनीत प्रसादरेड्डं धर्मकुटुम्बानां परशुरामवर्गस्य जयकुमारवर्गस्य लतादेवनन्दस्य शारदानन्दस्य आर्यनन्दस्य धर्मकुटुम्बानां गौडनवर्गस्य श्रीदुर्गा वासुगौडनन्दस्य कल्याणस्य प्रणमयनन्दस्य धर्मकुटुम्बानां भारतवर्गस्य हनुमंतरणस्य लक्ष्मणस्य पार्थानस्य रुक्मिणस्य आदित्यनस्य धर्मकुटुम्बानां सनातनवर्गस्य रघुचारिणस्य लावण्यनन्दस्य दीपकनन्दस्य पवननन्दस्य चन्द्रचारणस्य धर्मकुटुम्बानां सनातनवर्गस्य लोकेश्वरनस्य वेन्नलानन्दस्य जयम्मनस्य धर्मकुटुम्बानां नवनवर्गस्य कोटेश्वर रामस्य देशकुमारनस्य वेंकटसायनं मसिदानं धर्मकुटुम्बानां गार्गेयवर्गस्य संध्यारणस्य रविनन्दस्य भास्करनस्य धर्मकुटुम्बानां रोहणवर्गस्य कोटेश्वर आनन्दस्य शेषकुमारनन्दस्य वेंकटसायनन्दस्य अजितानन्दस्य धर्मकुटुम्बानां वेंकटसायनन्दस्य अजितानन्दस्य धर्मकुटुम्बानां गार्गेयगोत्रस्य संध्यारणस्य रविनन्दस्य भास्करनं धर्मकुटुम्बानां पालकायगोत्रस्य सोमयानन्दस्य रूपादेवीनन्दस्य शरण्यनन्दस्य लितीशनस्य दिनेशनं धर्मकुटुम्बानां शिवगोत्रस्य साईकिरणस्य हेमलतानन्दस्य शरदनन्दस्य
शैलजानन्दस्य पद्मानंद सहकुटुम्बानां मधुरपाल्गोदरस्य सुधाकररेड्डस्य सरोजनस्य वंशीकृष्णं च हरिजन फला विविध मयूखानं सहकुटुम्बानां अंगुडवर्गस्य वरुण कुमारिनं सुष्मन् धन्यः मदन मोहन च भूलसुलोनं सहकुटुम्बानां बुलफिलियानं सहकुटुम्बानां कौण्डिन्यवर्गस्य कौण्डिन्यवर्गस्य धनचक्रङ्गोण्डस्य राजेश्वरिनन्दस्य ऐश्वर्यङ्गोण्डस्य सनातनवर्गस्य सिद्धार्थनन्दस्य प्रियदर्शन शोभानन्दस्य शोभानन्दस्य सहकुटुम्बानां मोदनवर्गस्य गोपाललिट्टस्य श्रावणनन्दस्य गोवर्धनलिट्टस्य विजयलक्ष्मी सहकुटुम्बानां मार्कण्डवर्गस्य मार्कण्डवर्गस्य वेणुगोपालनन्दस्य मानेश्रीनन्दस्य विजयकानन्द सहकुटुम्बानां कुमारवर्गस्य अच्युतरेड्डिनन्दस्य पद्मानन्दस्य राजेशेट्टस्य नन्दनन्दस्य सहकुटुम्बानां विजयपालवर्गस्य रविशङ्करनन्दस्य रजनीनन्दस्य उमामहेश्वरनन्दस्य विजयलक्ष्मण सहकुटुम्बानां महेश्वरवर्गस्य विश्वनाथनन्दस्य निर्मलानन्दस्य अभिजित्नन्दस्य सहकुटुम्बानां भारतवर्गस्य मधुनारायणनन्दस्य निखिलानन्दस्य सहकुटुम्बानां गाजपुरवर्गस्य रमादेवीनन्दस्य मनोदरस्य सूर्यदानं सहकुटुम्बानां कौण्डिन्यवर्गस्य श्रीहरिहर भास्कर पल्लामराजश्रीमानन्दस्य मीनाक्षी देवनन्दस्य तेजस्विनं सहकुटुम्बानां टङ्गुटोटवर्गस्य सन्तोषेट्टस्य उषाश्रीनन्दस्य हंसिनी रेड्डिनन्दस्य प्रजयरेड्डन् हंसिनी रेड्डन् प्रजयरेड्डन् सहकुटुम्बानां कौण्डिन्यवर्गस्य वसन्तकोण्डं साहित्यं दीपानं दक्षिणं सावित्रिणं सहकुटुम्बानां मङ्गलवर्गस्य वीरप्रवीणरेड्डन् चैतन्यानन्दस्य सहस्रं निर्माणं सहकुटुम्बानां शिवगोत्रस्य सेन्थिलकुमारस्य स्टेल्लानन्दस्य सूर्यकुमारस्य वासुदेवनं सहकुटुम्बानां शिवगोत्रस्य सेन्थिलकुमारस्य सूर्यकुमारस्य वासुदेवनं सहकुटुम्बानां नागेन्द्र महासूत्रस्य रंजितकुमारस्य मनीषं रेणुकानन्दस्य ध्रुवनन्दस्य गौतमकुमारस्य सहकुटुम्बानां गौतमरुद्रस्य पट्टाभि कनकुमारस्य सौजन्यस्य वेङ्कटनागरस्य सहकुटुम्बानां सर्ववर्गस्य राजेन्द्रं शिवरामकृष्ण प्रसन्नं च बालाजी प्रसन्न सहकुटुम्बानां देवदस्य वीरवेङ्कट सत्यनारायणवर्णं च वर्णस्य सुधन्वर्पण लक्ष्मीकृष्णशयनं सुशीलं सहकुटुम्बानां वशिष्ठवर्गस्य वेङ्कट सोमराजन शिल्पनं दिया वेङ्कट सोमराजनस्य शिल्पनं दियानन्दस्य सज्जनं सहकुटुम्बानां श्रीवत्सवर्गस्य जगन्मोहनस्य बावनस्य लयमानसस्य भारतं सहकुटुम्बानां राजनागरस्य श्रीकल्याणस्य सुधारण श्री वैष्णव सहकुटुम्बानां इतरगोत्रस्य राकेश सहकुटुम्बानां रेणुगोत्रस्य अश्विनरेड्डिनन्दस्य पवननन्दस्य टीनारेड्डनस्य देवशेट्टन् सहकुटुम्बानां
दुर्गा प्रसन्न सुब्बलक्ष्मण यशवन्तवेङ्कटसाईकुमारस्य श्यामल गौरप्रियं दयाकुटुम्बानां सुवर्णत गोत्रस्य अग्निमित्राणां च श्रुतीनाम्यस्य आरुष्टत्व ज्ञानेश्वर रत्नमानां दयाकुटुम्बानां परिगोत्रस्य बबीतानां च गुणाद्यानां च गुणवर्धनं दयाकुटुम्बानां परिगोत्रस्य अनिलकुमारस्य सत्यस्वप्नानां निरीक्षणं च वञ्चितानां चन्द्रकलां दयाकुटुम्बानां सर्कलपत्रस्य मोहन रेड्डन सुस्तांत्रियान श्रीलक्ष्मण राजारेड्डन दयाकुटुम्बानां कमण्डलपत्रस्य रङ्गगौणस्य मंगमानस्य साईरङ्गुण तुलसीन दयाकुटुम्बानां चिन्तपत्रस्य वेङ्कटगुरुचरण कार्जुनास्य मधुरमानस्य महालक्ष्मी साई धृतीनां च श्रीनिवासराव सत्यवर्धन दयाकुटुम्बानां काप्रविनोदस्य राजेनांस्य निम्नस्य कृष्णानंस्य रंगमानं श्रीकान्तस्य मनोनं दोषणं दयाकुटुम्बानां पश्चिकामगोत्रस्य राधाकृष्णानंस्य ममतानंस्य दीपकं दयाकुटुम्बानां वैशालीनांस्य वेङ्कटरावणांस्य लीलानं दयाकुटुम्बानां वेङ्कटरावणांस्य लीलानांस्य दयाकुटुम्बानां कौंडिन्यपत्रस्य श्रीनिवास राजनान्यस्य कृष्णकुमारान्यस्य हृषिकेश श्रीलक्ष्मणान्यस्य नवीनान्यस्य अभिज्ञानं दयाकुटुम्बानां त्रैचर्यपत्रस्य धनुष्यकर्णान्यस्य मादृणान्यस्य साई कृष्ण वज्रमान दयाकुटुम्बानां भारतीयस्य पुल्लयनस्य हेमरतनस्य सिद्धार्थ साईचन्द्रनास्य भार्गवनस्य सार्वजन सुरतिजन दयाकुटुम्बानां कौंडिन्यपत्रस्य श्रीधर गौणान्यस्य रजितानन्दस्य हर्षवर्धनान्यस्य परिणयनं दयाकुटुम्बानां विचित्रपत्रस्य प्रभाकर रेड्डान्यस्य वानेश्वरान्यस्य नाग ईश्वर रेड्डन दयाकुटुम्बानां कौंडिन्यमणिपत्रस्य नरसिंहं सुमित्रणं कौंडिन्यमणिपत्रस्य नरसिंहस्य सुमित्रणस्य लक्ष्मीपतिनं च गीतानां च वेदानां आराधनं दयाकुटुम्बानां पार्वतीयकल्पत्रस्य पुल्लयनस्य हेमलतानं सिद्धार्थचन्द्रनं च दयाकुटुम्बानां बलिचित्रपत्रस्य वेङ्कटेश्वरनं च लक्ष्मीनं च वेङ्कटसाईचन्द्रनं दयाकुटुम्बानां बराबरपत्रस्य अजयकुमारनान्यस्य नागलक्ष्मणं च साईचन्द्रनं च राजेश्वरनान्यस्य मनोजानान्यस्य श्रेयानान्यस्य साईचन्द्रनान्यस्य राजेश्वरनं दयाकुटुम्बानां बराबरपत्रस्य नागार्जुनान्यस्य दयाकुटुम्बानां ओम नमो भगवते रुद्राय वाम ओम उत्तरमुखाय नमः गिरिराजनपत्रस्य श्रीनिवासरावणस्य सर्वविद्यानां सर्वभूतानां ब्रह्माधिपति
धनाश्वनस्य आदित्यनस्य पार्थसारथिनं सहकुटुम्बानां कौण्डिन्यशुभद्रस्य सुनीलस्य श्रीकान्तधीरसञ्जनां सहकुटुम्बानां प्रज्ञरशुभद्रस्य विजयगोपालनस्य लक्ष्मीकुमारनस्य शरचन्द्रनस्य सहकुटुम्बानां सतीशसूर्यवर्धस्य नागभूषणं च ललितानन्दस्य वीरेन्द्रं सुमर्शिनं च आश्रितानि सतीशमाध्यमया च सहकुटुम्बानां देवगोत्रस्य कुमारबाबुनन्दस्य प्रशान्तीनां च यजुर्वेदकुमारनन्दस्य वेङ्कटरमणानन्दस्य अनन्दमां सहकुटुम्बानां संगमपत्रस्य मधुसूदनस्य पद्मावतनस्य हरिप्रसादनस्य मन्दिरानस्य गगनानस्य चन्द्रप्रकाशं चन्द्रं ज्योत्स्नाप्रियानस्य देवीशनं सहकुटुम्बानां पैडिपार्वतस्य अमरेन्द्ररेड्डनस्य गंगारेड्डनस्य वसुमतीनन्दस्य विजयभास्करेड्डनस्य हरिप्रियानन्दस्य तन्वीरेड्डनस्य मन्वीरेड्डन सहकुटुम्बानां यनिसेट्टोदस्य रणकुमारनन्दस्य माधवीनन्दस्य चिन्मयादित्यनन्दस्य लिङ्गमनन्दस्य सुभद्रानन्दस्य सहकुटुम्बानां भारद्वाजगोत्रस्य लावण्यानन्दस्य यनिसेट्टोदस्य रणकुमारनन्दस्य माधवीनन्दस्य चिन्मय आदित्यनस्य लिंगन सुभद्रनं सहकुटुम्बानां भारद्वाजगोत्रस्य लिङ्गमनन्दस्य लावण्यस्य मणिहासनं सहकुटुम्बानां चण्डीश्वरगोत्रस्य विवेकानन्दनन्दस्य लीलावतीनन्दस्य विक्रान्तनन्दस्य पद्मिनन्दस्य मनस्विनन्दस्य हरिशनं सहकुटुम्बानां वैनालगोत्रस्य माधवीनं सहकुटुम्बानां तलाडिगोत्रस्य शेखरराम सरळितं तीक्षणं सहकुटुम्बानां कपिल महर्षिगोत्रस्य राजेश्वरनं पुष्पानन्दस्य अभिषेकं श्रुतिप्रियानन्दस्य सहकुटुम्बानां माधुर्यगोत्रस्य वेंकटगोपालकृष्णनन्दस्य सत्यबालसुन्दरनन्दस्य वेंकटसूर्य अच्युतराम सुवर्णनन्दस्य लीला हरिप्रियानं सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीनिवासनन्दस्य मालतनन्दस्य रश्मिकानं सहकुटुम्बानां नितीशं नितिकानं सहकुटुम्बानां भार्गवरश्वरस्य वंशीकृष्णनन्दस्य ललितानन्दस्य पट्टाभि रामानन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य सहकुटुम्बानां काशीश्वरस्य लक्ष्मीनन्दस्य आदित्यरामनन्दस्य सहकुटुम्बानां जयशेखरभद्रस्य नरसेनस्य ललितानन्दस्य वरुणकुमारस्य तरुणस्य वन्दनानं सहकुटुम्बानां अक्षयगोत्रस्य सुब्रह्मण्यनन्दस्य पल्लवीनन्दस्य नव्यश्रीनन्दस्य साईचरणनन्दस्य सहकुटुम्बानां रेजलगोत्रस्य नटशेखरनन्दस्य अरुणकुमारं तरुणस्य वन्दनानं सहकुटुम्बानां चन्द्रगोत्रस्य सुब्रह्मण्यनन्दस्य पल्लवीनन्दस्य नव्यश्रीनन्दस्य साईचरणं सहकुटुम्बानां नगरगोत्रस्य श्रीनिवास दिव्यस्य वैद्यनं सहकुटुम्बानां चण्डीश्वरगोत्रस्य अश्वत्थानन्दस्य प्रियमातनन्दस्य राहुलनन्दस्य राघवेन्द्र सहकुटुम्बानां श्यामरावणस्य निर्मलाकुमारस्य दिवाकरमण्डलं सहकुटुम्बानां अश्वेश्वरगोत्रस्य रमेशकुमारनन्दस्य प्रचनाक्षनन्दस्य सहकुटुम्बानां
संतोष महेश संतोष रिटर्न मिस्या जय रिटर्न धर्मन सुरलोक महेंद्र मिस्या महेंद्र मिस्या वाण मिस्या स्नेहान तायचरण मिस्या मनोज संजय मल्लिकार्जुन वर्तन दयाब्रह्मानम कौशिक गोत्रस्य आलोक कुमार मिस्या रंजित कुमार मिस्या हिमानन प्रियांचल दयाब्रह्मानम श्रीवासपत्र सूर्य कुमार मिस्या उमा औषाराम मिस्या महाजन संदीप दयाब्रह्मानम भारतनवत्रस्य कौशिकवत्रस्य श्रीवासपत्रस्य सूर्यकुमारं शशानामिस्य महाजन संदीपं दयाब्रह्मानं जनार्दनवत्रस्य बालयामि जगन्नाथस्य आनन्दनामस्य सौजन्यनामस्य तनो श्रीलक्ष्मणं नवविकासलक्ष्मणं दयाब्रह्मानं वेदवत्रस्य रामकृष्णस्य सीतालक्ष्मणस्य श्रीलक्ष्मणस्य श्रीलक्ष्मीनामस्य अन्नपूर्णानं दयाब्रह्मानं भिक्षुमाश्वत्र सत्यनारायणस्य भिक्षुमार्षिकोत्रस्य सत्यनारायणस्य उमादेवी नामस्य वरुणकुमार नामस्य दिव्यानामस्य आद्यानामस्य युवन्नं दयाब्रह्मानं कौलिन्यस्य महार्षिकोत्रस्य प्रकाशनामस्य चन्द्रकरणस्य विष्णुवर्धनस्य राशनस्य शासनं दयाब्रह्मानं कौशिकोत्रस्य सौरवस्य दिवाकर रवींद्र यादवस्य रक्षितानंदस्य शिवानंदस्य सहब्रह्मानं आर्यकुमारस्य रंगरस्वामीस्य पद्मावतीनंस्य अनंतस्करस्य अर्चना राजेश्वरस्य दयाब्रह्मानं मुख्यप्रवृत्तस्य नरसिंहरावस्य रतनस्य लक्ष्मीकान्तनामस्य हेमन्तस्य शैललक्ष्मीनाथस्य शान्तिनाथस्य साधनं दयाब्रह्मानं विंध्यदेवरवत्रस्य वेंकटरेड्डस्य श्रीदेवीनामस्य विभितानं दयाब्रह्मानं रेजलवत्रस्य राघवेश्वररावनामस्य रेजलवत्रस्य राजेश्वररावनामस्य रमादेवीनामस्य रविकृष्णनामस्य दयादेवनं धन्नागसायिनं दयाब्रह्मानं रमणचक्रवर्तस्य वेणुगोपालनामस्य वेणुगोपालनामस्य ब्रह्मणि चक्रवर्तस्य माधवनामस्य मोहिनी शान्तिनं दीर्घसायिनं दयाब्रह्मानं अनन्तरस्य श्रीनिवासनामस्य मन्दिरसायिनं विज्ञानं दयाब्रह्मानं अखिलानं दयाब्रह्मानं काश्यपशूद्रस्य निखिलं दयाब्रह्मानं काश्यपशूद्रस्य निखिलं दयाब्रह्मानं बालगोत्रस्य महेन्द्रटं गिरिजनं शशिकरटं दयाब्रह्मानं चण्डोजुगोत्रस्य रवीनामस्य राधिकानं अविनाशनामस्य शिवानंद दयाब्रह्मानं पुनिकरवत्रस्य वेंकटनारायणं सुविचारजनस्य दयाब्रह्मानं पैडिपालवत्रस्य वीरवेंकट कोटवीरवेंकट सत्यनारायणस्य श्रीलक्ष्मणस्य साई दुर्गाप्रसादनामस्य वेंकट केदानं दयाब्रह्मानं